वेतालकथा इन्द्रजालगन्धर्वमाययोः भेदः। दृढव्रती त्रिविक्रमः पुनश्च वृक्षसमीपम् आगत्य वृक्षशाखायां लम्बमानं शवम् अवतार्य स्कन्धे आरोप्य यथा पूर्वं मौनं श्मशानाभिमुखं प्रस्थितवान्। तदा शवान्तर्गतः वेतालः अवदत्, राजन्, महत् कष्टं सहमानः सन् अपि तिलमात्रेण अपि विचलितः नास्ति भवान्। भवतः दर्शनेन मयि करुणा उत्पद्यते। कस्यचित् देशस्य राज्ञा सता भवता सेवकः इव परिश्रमः क्रियमाणः अस्ति खलु। निरर्थकं कार्यम् इदं। प्रायशः काश्चित् क्षुद्रशक्तिं वशीकृत्य तद्वारा अन्त्यरहिताः अपूर्णाः अपेक्षाः पूरणीयाः इति भवतः इच्छा अस्ति इति भाति। किन्तु दैवीशक्तयः वशीकृताः चेत् अपि ताभिः पूर्यमाणाः अपेक्षाः तात्कालिक्यः एव। ततः प्राप्यमाणा मनःशान्तिः अपि क्षणिका एव। अन्ते मनसः शान्तिम् एव नाशयन्ति ताः शक्तयः। एवं स्थिते का कथा क्षुद्रशक्तीनाम्? एतस्य उदाहरणरूपेण जन्मना कुरूपिण्याः राजकुमार्याः कथां श्रावयामि। या च विश्वसुन्दरीत्वं प्राप्तुम् अवकाशं प्राप्य अपि तादृशस्य भाग्यस्य उपेक्षां कृतवती। तां कथां श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। पूर्वं जीमूतवर्मा नाम राजा मणिपुरं पालयन् आसीत्। सः अत्यन्तं सुन्दरः आसीत्। राज्ञी सुधावती अपि सुन्दरी एव। बहुकालं यावत् तयोः अपत्यं न आसीत्। इष्टदेवतायाः अनुग्रहेण चिरकालानन्तरं ताभ्यां पुत्री तु प्राप्ता। किन्तु सा पुत्री कुरूपिणी आसीत्। पुत्र्याः रूपदर्शनेन खिन्नौ राजा राज्ञी च चिन्ताक्रान्तौ जातौ। किन्तु स्वस्य अपत्ये मातापित्रोः प्रीतिः सहजा एव खलु। तदनुगुणं राजा राज्ञी च महत्या प्रीत्या पुत्रीं पालयतः स्म। मणिमञ्जरी इति पुत्र्याः नामकरणम् अपि कृतं ताभ्याम्। एवम् एव दिनानि वर्षाणि च अतीतानि। यद्यपि मणिमञ्जरी कुरूपिणी आसीत्, तथापि तस्याः कण्ठः तु सुमधुरः आसीत्। यदा सा 12 वर्षीया जाता तदा एव सा सङ्गीतविद्यायां प्रावीण्यं सम्पादितवती आसीत्। वीणावादनमपि अभ्यस्तम् आसीत् तया। यदा सा वीणावादनं करोति स्म तदा सर्वे अपि मन्त्रमुग्धाः सन्तः गानलोके विहरन्ति स्म। प्रवर्धमाना मणिमञ्जरी यदा प्राप्तवयस्का जाता तदा मणिमञ्जर्याः विवाहः समस्यारूपेण परिणतः अभवत्। जीमूतवर्मा सुधावती च नितरां चिन्ताक्रान्तौ जातौ। कुरूपिणीं पुत्रीं को वा राजकुमारः वृणुयात् इत्येव तयोः चिन्ता आसीत्। एवं स्थिते कदाचित् पूर्णिमायाः रात्रौ मणिमञ्जरी एकाकिनी एव उद्याने अशोकवृक्षस्य अधः उपविश्य वीणां वादयन्ती गायन्ती आसीत्। तदा आकाशमार्गेण विहरन्ती आगता वेदचन्दना नामिका गन्धर्वकन्या सङ्गीतं शृण्वती मणिमञ्जरीं दृष्ट्वा उद्याने अवतीर्य युवराज्ञ्याः समीपं गत्वा, अद्भुतम्, अपूर्वा गानसुधा! अस्माकं गन्धर्वलोके अपि एतावत् सुन्दरकण्ठेन कोऽपि न गायति इति वदन्ती मणिमञ्जरीं श्लाघितवती। अनिरीक्षिततया जातया एतया घटनया भ्रान्ता युवराज्ञी
गीतगानं स्थगयित्वा झटिति उत्थाय महता आश्चर्येण सुवर्णप्रतिमासदृशीं गन्धर्वकन्यां निर्निमेषं पश्यन्ती स्थितवती। आश्चर्येण पश्यन्त्याः मणिमञ्जर्याः मनसि जायमानान् भावान् अवगतवती वेदचन्दना स्वस्य अङ्गुल्यां स्थितं प्रवालयुक्तम् अङ्गुलीयकं मणिमञ्जर्याः अङ्गुल्यां योजयन्ती युवराज्ञी, एतत् अङ्गुलीयकं महिमान्वितम् अस्ति। या एतत् अङ्गुलीयकं धरति सा इतरैः मादृशी सुन्दरी इव दृश्यमाना भवति। अतः इतः परं भवत्या स्वकुरूपतायाः विषये चिन्तनीयं नास्ति। किन्तु भवती स्वस्य नूतनं रूपं द्रष्टुं न शक्नोति। अङ्गुलीयकं धृत्वा कदापि भवत्या मन्दिरं न गन्तव्यम्। तथा गतं चेत् अङ्गुलीयकस्य प्रभावः तेन शाश्वतरूपेण नष्टः भविष्यति इति उक्त्वा आकाशमार्गेण प्रतिगतवती। प्रवृत्तं सर्वं स्वप्ने वा वास्तवे वा इति अजानती आश्चर्यचकिता मणिमञ्जरी यावत् परितः पश्यन्ती आसीत् तावता तदीयौ मातापितरौ तत्र आगतवन्तौ। अशोकवृक्षस्य अधः स्थितां कान्त्या प्रकाशमानां युवतीं दृष्ट्वा आश्चर्यचकितौ जातौ तौ। अन्ते जीमूतवर्मा युवत्याः पार्श्वे विद्यमानां पुत्र्याः वीणाम् अभिज्ञाय भवती का? मम पुत्री मणिमञ्जरी कुत्र? इति तां पृष्टवान्। मणिमञ्जरी क्षणं यावत् विचिन्त्य तात इति वदन्ती पितरम् आलिङ्गितवती। राजा राज्ञी च पुत्र्याः स्वरम् अभिज्ञातवन्तौ, किन्तु रूपभेदात् भ्रान्तौ तौ। किं करणीयम् इति अजानन्तौ तौ तां युवतीम् एव पश्यन्तौ स्थितवन्तौ। तदा मणिमञ्जरी देवचन्दनानामिकायाः गन्धर्वकन्यायाः मेलनं, तया कृतम् अङ्गुलीयकदानम्, अङ्गुलीयकस्य कारणतः जातं रूपपरिवर्तनं च पितरौ विस्तरेण निवेदितवती। कथञ्चित् पुत्र्याः कुरूपस्य निवारणं तु जातं खलु इति सन्तुष्टौ जीमूतवर्मा सुधावती च। अनन्तरदिने प्रासादे गन्धर्वकन्यायाः वेदचन्दनायाः स्वरूपेण स्थितां युवराज्ञीं दृष्ट्वा तदीयाः परिचारिकाः अत्यन्तं चकिताः अभवन्। ताः परस्परं वदन्त्यः आसन्, एषा सुन्दरी महाराजस्य बन्धुः स्यात्, युवतिः नाम ईदृशी स्यात्। अस्माकं युवराज्ञीं पश्यन्तु तावत्, कीदृशं कुरूपं तत्। लवमात्रेण अपि द्वयोः साम्यं न दृश्यते इति। युवराज्ञी क्षणं विचिन्त्य, मालती, वसन्ते, नीरदे, किमर्थं तथा पश्यन्ति भवत्यः? अत्र आगच्छन्तु तावत् इति उक्तवती। युवराज्ञ्याः ध्वनिम् अभिज्ञाय ताः अपि परिचारिकाः तस्याः समीपं गत्वा, क्षम्यतां युवराज्ञी, कस्यचित् महर्षेः अनुग्रहः जातः अस्ति इति भाति। देवकन्यानां रूपम् अपि अतिशेते भवत्याः सौन्दर्यम् इति प्रशंसां कृतवत्यः। किन्तु युवराज्ञ्याः मनसि अन्यः एव कश्चन विचारः बाधते स्म। इतरेषां दृष्ट्या तु अहं विश्वसुन्दरी एव, किन्तु अहम् एव मम सौन्दर्यं द्रष्टुम् असमर्था अस्मि इति खिन्ना आसीत् सा। एवं स्थिते कदाचित् तस्याः जन्मदिनम् आगतम्। यथा पूर्वं महाराजः मनोरञ्जककार्यक्रमान् आयोजितवान् आसीत्। कार्यक्रमस्य अन्ते कश्चित् ऐन्द्रजालिकः सहकारिभिः सह प्रदर्शनार्थम् आगतवान्। तेन सह तदीया प्राप्तवयस्का पुत्री अपि आगता आसीत्। तस्याः कण्ठे वाद्यं लम्बते स्म। ऐन्द्रजालिकः एकस्य आम्रबीजस्य उपरि कण्डोलमेकं न्यञ्च
ताम्रतन्त्रीयुक्तं दण्डं कण्डोलं परितः सकृत् भ्रामितवान्। मन्त्रोच्चारणमपि आरब्धवान्। पुत्री वाद्यं वादयति स्म। किञ्चित् कालानन्तरम् ऐन्द्रजालिकः कण्डोलम् अपसारितवान्। तदा तत्र आम्रस्य लघु सस्यम् आसीत्। तस्मिन् सस्ये रमणीयम् एकं दाडिमफलमपि आसीत्। अद्भुतम्, अपूर्वम् इन्द्रजालं प्रदर्शितवान् अस्ति ऐन्द्रजालिकः इति वदन्तः उपस्थिताः जनाः हर्षं प्रकटितवन्तः। ऐन्द्रजालिकः हसन्, आम्रसस्ये दाडिमम् अस्ति, रुचिमपि आस्वादयन्तु तावत् इति वदन् फलं खण्डशः कर्तयित्वा पार्श्वे स्थितेभ्यः वितीर्णवान्। ते सर्वे अपि तानि फलानि खादन्तः। अहो विचित्रम्, दर्शनेन दाडिमम्, रुचिः तु बीजपूरस्य इति वदन्तः करताडनं कृतवन्तः। अनन्तरम् ऐन्द्रजालिकः पुनश्च कांश्चन प्रयोगान् प्रदर्श्य अन्ते स्वपुत्रीं प्रदर्श्य, प्रभो, एषा मम अद्वितीया पुत्री। अहम् एतां नागकन्यां भावयामि, किन्तु यदा अहम् एतस्याः विवाहार्थं प्रयत्नं करोमि तदा एतां पश्यन्ति ते कुरूपिणी इति वदन्तः पालयन्ते। किन्तु भवन्तः सर्वे अवलोकन्ताम् एताम् इति वदन् अस्पष्टशब्दैः मन्त्रोच्चारणं कुर्वन् मन्त्रदण्डेन पुत्रीं स्पृष्टवान्। अनुक्षणं तस्य पुत्री नागकन्या इव नागफणायाः आकारस्य मुकुटेन आभूषणैः च सह दृष्टिगोचरा अभवत्। तत्र विद्यमानाः सर्वे अपि आश्चर्यचकिताः अभवन्। आनन्देन करताडनं कृतवन्तः ते। ऐन्द्रजालिकः विनयेन शिरः अवनमय्य तत्रत्यान् नमस्कृत्य मन्त्रदण्डेन पुत्रीं स्पृष्ट्वा तां यथापूर्वं कृतवान्। अनन्तरं महाराजम् उद्दिश्य, प्रभो, भवत्सु सर्वेषु मम निवेदनम् अस्ति। एतावत्पर्यन्तं मया यत् प्रदर्शितं तत्सर्वं यक्षिणीविद्यया कृतं भ्रममात्रम् इति उक्तवान्। महाराजः ऐन्द्रजालिकं प्रशंस्य तस्मै उपायनरूपेण 1,000 सुवर्णनाणकानि दत्तवान्। मातापितृभ्यां सह वेदिकायाम् उपविश्य इन्द्रजालस्य प्रदर्शनं पश्यन्ती स्थिता राजकुमारी अव्यक्तभावनया उद्विग्ना सती आसनात् उत्थाय ऐन्द्रजालिकाय स्वस्य प्रभावी अङ्गुलीयकं दत्तवती। तम् उद्दिश्य, मम जन्मदिनसन्दर्भे भवते दीयमानम् अस्ति एतत् उपायनम्। अत्र भवतः यक्षिणीविद्यासदृशी गन्धर्वमाया अस्ति, सम्यक् परीक्षताम् इति उक्त्वा अन्तःपुरं गतवती। वेतालः एवं कथां समाप्य त्रिविक्रमम् उद्दिश्य, भोः राजन्, कुरूपिण्यै राजकुमार्यै दैवनिर्णयानुसारम् एव गन्धर्वकन्यया अङ्गुलीयकं दत्तम् इति भावयामि अहम्। अङ्गुलीयकस्य साहाय्येन स्वेन इष्टः राजकुमारः तया परिणेतुं शक्यः आसीत्। तथा अकुर्वती सा अमूल्यम् अङ्गुलीयकम् ऐन्द्रजालिकाय उपायनरूपेण दत्तवती। तस्मिन् क्षणे किं सा विवेकभ्रष्टा अभवत्, अथवा अङ्गुलीयकस्य महत्त्वम् एव न अवगतवती वा सा? मम एतयोः सन्देहयोः उत्तरं जानन् अपि यदि भवान् न वदति तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति उक्तवान्। तदा त्रिविक्रमः, यद्यपि गन्धर्वकन्यया महिमान्वितम् अङ्गुलीयकं दत्तम् आसीत्, तथापि तस्य अङ्गुलीयकस्य महिम्नः काश्चन सीमाः आसन्। एतत् वयं जानीमः एव। इतरैः प्रशंसनयोग्यं रूपं वास्तविकतया मम नास्ति। गन्धर्वकन्यायाः कृपया एव इदं रूपं प्राप्तम् अस्ति।
इति स्वाभिमानिनी राजकुमारी कदापि न विस्मृतवती आसीत्। न केवलं तावत्, अङ्गुलीयकं धृत्वा सा कदापि मन्दिरं गन्तुं न शक्नोति स्म। यदि सा तथा अगमिष्यत् तर्हि अङ्गुलीयकस्य प्रभावः नष्टः अभविष्यत्, कुरूपस्य प्रकटनम् अभविष्यत्। यदि विवाहविषये चिन्तयामः तर्हि ज्ञायते यत् ऐन्द्रजालिकस्य पुत्र्याः राजकुमार्याः च परिस्थितौ न कोऽपि भेदः इति। वास्तवे तु ऐन्द्रजालिकपुत्री नागकन्या न आसीत्, तथैव राजकुमारी अपि गन्धर्वकन्या न आसीत्। एकम् इन्द्रजालात् जातं चेत् अपरं गन्धर्वमाया जातम् आसीत्। मन्त्रतन्त्रैः सम्पादितं रूपैश्वर्यादिकं शाश्वतं न, तेन आत्मतृप्तिः अपि न भवति, आनन्दः अपि न भवति इति सा अवगतवती आसीत्। अतः एव सा अङ्गुलीयकम् ऐन्द्रजालिकाय दत्तवती। एतेन तस्याः बुद्धिमत्ता विशालहृदयता च प्रदर्शिता अभवत्। एतादृशेन कार्येण आत्मशुद्धिः भवति। बुद्धिहीनैः मूर्खैः वा क्रियमाणं कार्यं न एतत् इति उक्तवान्। एवं राज्ञा मौनभङ्गः कृतः आसीत् इति कारणतः शवान्तर्गतः वेतालः पुनश्च अदृश्यः भूत्वा वृक्षम् आरुह्य लम्बमानः स्थितवान्।